श्रीमान् वेङ्कटनाथार्य कवितार्किः केसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि सन्तः श्रीरङ्गपृथ्वीशचरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरे नमः। सन्तः श्रीरङ्गपृथ्वीशचरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरे नमः। वरदाय परं नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजां यदुपज्ञमशेषतः पृथिव्यां प्रतितो राघवपादुका प्रभावः। वरदाय परं नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजां यदुपज्ञमशेषतः पृथिव्यां प्रतितो राघवपादुका प्रभावः। पुष्पपद्धति द्वादशी शौरे सञ्चारकालेषु पुष्पवृष्टिदिवश्च्युता पर्यवस्यति यत्रैव प्रपद्येतां पदावनिं। शौरे सञ्चारकालेषु पुष्पवृष्टिदिवश्च्युता पर्यवस्यति यत्रैव प्रपद्येतां पदावनिं। दैवतं मम जगत्त्रयार्चिता दिव्यदम्पति विहारपादुका पाणिपादकमलार्पणातयोः या भजन्त्यनुदिनं सभाजनं। तव रङ्गराजमणिपादुनतो विहितार्हणः सुरसरित्पयसा अवतंश्च चन्द्रकलया गिरीशो नवकेतकीतलम् इवार्पयति कुसुमेषु समर्पितेषु भक्तैः त्वयि रङ्गेश पदावनि प्रदीमः। षट्कोपमुनेस्त्वदेकनाम्नः सुभगं यत्सुरभित्वम् अस्य नित्यं। पदे परस्मिन् भुवने विधातुः पुण्यैः प्रसूनैः पुलिनेशरैव मध्ये च पादावनि सह्यसिन्धोः आसीच्चतुस्थानमिवार्चनं ते तवैव रङ्गेश्वरपादरक्षे सौभाग्यम् अव्याहताम् आप्तुकामाः सुरद्रुमाणां रसवै सुजातैः अभ्यर्चयन्ति अप्सरसो मुहुस्त्वां निवेशितां रङ्गपदे पदाब्जे मन्ये सपर्यां मणिपादरक्षे त्वदर्पणात् आपतिताम् अपश्यत् गाण्डीवदन्वा गिरिशोत्तमाङ्गे पत्राणि रङ्गनृपतेर्मणिपादरक्षे द्वित्राण्यपि त्वयि समर्प्य विभूतिकामाः पर्यायलब्धपुरुहूतपदाशुशचीनां पत्राङ्गुराणि विलिखन्ति पयोदरेषु निर्वर्तयन्ति तव ये निचितानि पुष्पैः वैहारिकानि उपवनानि वसुन्धरायां कालेन ते कमललोचनपादरक्षे क्रीडन्ति नन्दनवने कृतिनः पुमांसः अर्चन्ति ये मुरभितो मणिपादरक्षे भावात्मकैरपि परं भवतीं प्रसूनैः मन्दारधामसुभगैर्मकुटैरजस्रं बृन्दारकाः सुरभयन्ति पदं तदीयम्। अस्पृष्टदोषपरिमर्शमलङ्घ्यमन्यैः अस्तापचेयमखिलं पुरुषार्थवर्गं चित्रं जनार्दनपदावनिसाधकानां त्वय्यर्पिताः सुमनसः सहसा फलन्ति वन्दारुभिः सुरगणैः त्वयि सम्प्रयुक्ता माला विभाति मधुसूदनपादरक्षे विक्रान्तविष्णुपदसंशयबद्धसख्या भागीरथीव परिरम्भणकाङ्क्षिणी ते येनामरङ्गनृपतेर्मणिपादुके त्वाम् अभ्यर्चयन्ति कमलैरधिकर्तुकामाः आरोपयत्यवहिता नियतिक्रमात् तान् कल्पान्तरीयकमलासनपत्रिकासु त्वय्यर्पितानि मनुजैर्मणिपादरक्षे दूर्वाङ्गुराणि सुलभान्यथवा तुलस्यः साराधिकाः सपतिरङ्गनरेन्द्रशक्त्या संसारनागतमनौषधयो भवन्ति आराध्य नूनम् असुरार्दनपादुके त्वाम् आमुष्मिकाय विभवाय सहस्रपत्रैः मन्वन्तरेषु परिवर्तिषु देवि मर्त्याः पर्यायतः परिणमन्ति सहस्रनेत्राः धन्यैस्त्वयि त्रसरक्षकपादरक्षे पुष्पाणि काञ्चनमयानि समर्पितानि विश्रंसिना विनमतो गिरिशोत्तमाङ्गात् आरक्वधेन मिलितानि अपृथक् भवन्ति विश्वोपसर्गशमनं त्वयि मन्यमानैः वैमानिकैः प्रणिहितं मणिपादरक्षे पद्मासहाय पदपद्मनकाक्षिसस्ते पुष्पोपहारविभवं पुनरुक्तयन्ति नागौकसां शमयितुं प्रतिपन्ति वर्गान् नादे पदं त्वयि निवेशयितुं प्रवृत्ते
त्वत्संश्रितां विजहतस्तुलसीं वमन्ति प्रस्थानगाहलरवान् प्रथमं दिरेपाः रङ्गेशपादपरिभोगसुजातगन्तां सम्प्राप्य देवी भवतीं सगदिव्यपुष्पैः नित्योपदर्शितरसं न किलान्त्रियन्ते नाभिसरोजमपि नन्दनचन्द्रिकाः रागेव काञ्चनपदावनिपुष्पवर्षात् संवर्तिते शमितदैत्यभयैः सुरेन्द्रैः पद्मेक्षणस्य पदपद्मनिवेशलाभे पुष्पाभिषेकमुचितं प्रतिपद्यसे त्वं दिशि दिशि मुनिपत्न्यो दण्डकारण्यभागे न जगति बहुमानान् नूनमद्यापि मूलं रघुपतिपदरक्षे त्वत्परिष्कारहेतोः अपचितकुसुमानां नून आश्रमानोकहानां घटयसि परिपूर्णान् कृष्णमेघप्रचारे कृतिभिः उपकृतैस्त्वं केतकी गर्भभद्रैः वरतनुपरिणामात् वामतः श्यामलानां प्रणतिसमयलग्नान् पादुके मौलिचन्द्रान् परिचरणनियुक्तैः पादुके रङ्गभर्तुः पवनतनयमुख्यैः अर्पितां त्वत्समीपे विनतविधिमुखेभ्यः निर्विशेषां धीरेपाः कथमपि विभजन्ते काञ्चनीं पद्मपङ्क्तिं विधिशिवपुरुहूतस्पर्शितैर्दिव्यपुष्पैः त्वयि सह निबधन्तः दत्तदुद्यानभृङ्गाः मधुरिपुपदरक्षे मञ्जुभिः स्वैर्निनादैः अविदितपरमार्थान् नूनम् अध्यापयन्ति प्रशमयति जनानां सज्वरं रङ्गभर्तुः परिसरचलितानां पादुके चामराणाम् अनुदिनमुपयातैः उत्थितं दिव्यपुष्पैः निगमपरिमलं ते निर्विशन् गन्धवाहः अखिलभुवनरक्षा नाटिकां दर्शयिष्यन् अनिमिषतरुपुष्पैः अर्चिते रङ्गमध्ये अभिनयम् अनुरूपं शिक्षयत् आत्मना त्वां प्रथमविहितलास्यः पादुके रङ्गनाथः अगलितनिजरागां देवि विष्णो पदं दत् त्रिभुवनमहनीयां प्राप्य सन्ध्यामिव त्वां भवति विभुतमुक्तैः स्पष्टतारानुषङ्गं परिसरपतितैस्ते पारिजातप्रसूनैः व्यञ्जन्ते ते विभवमनकं रञ्जयन्तः श्रुतीर्णः प्राध्वं रङ्गक्षितिपदिपदं पादुके धारयन्त्याः नाथैरन्तर्निहितनिगमैः नन्दनोद्यानभृङ्गाः दिव्यैः पुष्पैः स्नपितवपुषो देवि संस्नादिकास्ते किं पुष्पैस्तुलसीदलैरपि कृतं दूर्वापि दूरे स्थिता त्वत्पूजासु मुकुन्दपादुकृपया त्वं कामधेनुः सदां प्रत्यग्राहृतदर्पपल्लवलवग्रासोऽपि लाशोन्मुखी धेनुस्तिष्ठतु वा वसिष्ठभवनद्वारोपकण्ठस्थले चूडारग्वदरजसा चूर्णस्नपनं विधायते पूर्वं रङ्गेशपादुके त्वाम् अभिषिञ्चति मौलिगङ्गया शम्भुः चूडारग्वदरजसा चूर्णस्नपनं विधायते पूर्वं रङ्गेशपादुके त्वाम् अभिषिञ्चति मौलिगङ्गया शम्भुः कवितार्घ्य सिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यकृतिषु श्रीरङ्गनाथपादुका सहस्रे पुष्पपद्धति द्वादशी परागपद्धति पान्तवः पद्मनाभस्य पादुका केळिपांसवः अहल्यादेहनिर्माणपर्यायपरमाणवः पान्तवः पद्मनाभस्य पादुका केळिपांसवः अहल्यादेहनिर्माणपर्यायपरमाणवः तव सञ्चरणात् रजोविधूतम् इति तं रङ्गनरेन्द्रपादरक्षे अलमेततान् अविलानि कर्तुं कथकक्षोदैवासु मानसानि पुनरुत्थितपितामहानुभावाः पुरुषाः केचिदमि पुनन्ति विश्वं मधुवैरिपदारविन्दबन्धोः अपरागस्तव पादुके परागैः अभियुक्तजनो निजार्पकाणां बहुशो रङ्गनरेन्द्रपादरक्षे अवलेपपिशाचमोचनार्थं रजसालिम्पति तावकेन देहान् शिरसा परिगृह्य लोकपालाः तव रङ्गेश्वर पादुके रजांसि
विषमेषु बलेषु दानवानां व्यपनीतानि आविशन्ति कृतिनः शिरसा समुद्वहन्तः कतिचित् केशवपादुके रजस्ते रजसस्तमसोऽपि दूरभूतं परिपश्यन्ति विशुद्धमेव सत्त्वम् अधिकं पदम् आश्रितोऽपि वेदाः प्रयतो रङ्गधुरीनपादरक्षे अभिवाञ्छति शङ्गमं परागैः अभिजातैस्तव देविनाभिजातः शुद्धसत्त्ववपुषैव भवत्या पादुके विरजसौ हरिपादौ अस्तु किं पुनरितं रजसा ते शुद्धसत्त्वमयतामनुजानां तत्रजस्तव तनोति पादुके मानसानि अकठिनानि देहिनां प्रस्तरस्य पदवीकदस्य यत् व्याचकारमुनिधर्मतारतां रङ्गेशयस्य पुरुषस्य जगद्विभूत्यै रत्यापरिक्रमविदौ मणिपादरक्षे सीमन्तदेशमनवद्य सरस्वतीनां सिन्दूरयन्ति भवती झरिताः परागाः मान्येन रङ्गनृपतेः मणिपादरक्षे चूडापदानि रजसा तव भूषयन्तः कालक्रमेण भजतां कमलासनत्वं नाभिसरोजरजसां निवसन्ति मध्ये मातर्मुकुन्दचरणावनितावकीनाः चिन्तावशीकरणचूर्णविशेषकल्पाः सञ्चारपांसुकणिकाः शिरसा वहन्तो विश्वं पुनन्ति पदपद्मपरागलेशैः आयोजितानि अलमदिभिः अनन्यलभ्ये पादावणीश्रुतिवधू पटवासकृत्ये त्वत्सञ्चरप्रचलितानि रजांसि शौरेः प्रख्यापयन्ति पदपद्मपरागशोभां मूर्ध्नाम् अम्बमुरभिन्मणिपादरक्षे येषां कदापि रजसा भवती पुनाति त्वामेव ते सुकृतिनः स्नपयन्ति काले मन्दारधामरजसा मकुडच्युतेन रत्या विहाररजसा परिदूषराङ्गीं रङ्गेश्वरस्य ललितेषु महोत्सवेषु प्रस्फोटयत्यवनतो मणिपादुके त्वां गौरीपतिः स्वयमिभाजिनपल्लवेन नेदीयसां निजपरागनिवेशपूर्वं स्पृष्ट्वा शिरांसि भवती भवरोगभाजां गाढं निबीड्य गरुडध्वजपादरक्षे मानग्रहं शमयतीव परैरसाध्यम् आपादवल्लभतनोः अकुमारयूनः पादावनी प्रविशतो यमुनानि कुञ्जन् आसीदनङ्गसमरात् पुरतः प्रवृत्तः सेनापरागैव ते पदवीपरागः गङ्गापकातटलता गृहमाश्रयन्त्याः पादावनी प्रचलितां पदवीरजस्ते प्रायेण पावनतमं प्रणतस्य शम्भोः उद्दूलनं किमपि नूतनमातनोति अन्ते तदा त्वमविलम्बितमानयन्ती रङ्गात् भुजङ्गशयनं मणिपादरक्षे कामं निवर्तयितुमर्हसि सञ्ज्वरं मे कर्पूरचूर्णपटलैरिव धूलिभिस्ते रङ्गेशपादसगधर्मचरी त्वदीयान् मौलो निवेश्य महितान् पदवीपरागान् सन्तत्रिवर्गपदवीम् अतिलङ्घयन्तः मौलौ पदं विदधते विबुधेश्वराणां मादस्तदा माधवपादरक्षे त्वयि प्रसक्तं त्वरयोपयान्त्यां परामृशेयं पदवीपरागं प्राणैः प्रयाणाय समुज्जिहानैः तदा गता राघवपादरक्षे सम्पश्यमानेषु तपोधनेषु आसीदहल्या तव पांशुलेशैः अपांशुलानां स्वयमग्रकन्या पश्यामि पद्मेक्षणपादरक्षे भवाम्बुधिं पादुमिव प्रवृत्तान् भक्तोपयानत्वरया भवत्याः पर्यस्यमानान् पदवीपरागान् पञ्चायुधि भूषणमेव शौरेः यतस्तवैते मणिपादरक्षे वितन्वते व्याप्तदिशपरागाः सन्तोदयान् चद्रुचमूपरागान् परिणतिमकठोरां प्राप्तया यत्प्रभावात् अलवदशिलया स्वान् गौतमो धर्मधारान् पुनरुपजनिशङ्गा वारकं पादुके तत् प्रशमयति रजस्ते रागयोगं प्रजानां
रजनिविगमकाले रामगातां पठन्तः कुशिकतनयमुख्याः पादुके भावयन्ते उपलशकलशक्यैः त्वत्परागैरकाण्डे जनितमुनिकलद्रान् दण्डकारण्यभागान् सुपशरणिरजोभिर्शोभयन्ती धरित्रीं परिणतिरमणीयान् प्रक्षरन्ती पुमर्तान् भवसि भुवनवन्द्या पादुके रङ्गभर्तुः शरणमुपगतानां शाश्वती कामधेनुः पवनतरलितस्ते पादुके रङ्गभर्तुः विहरणसमयेषु व्याप्तविश्वपरागाः विषमविषयवर्त्म व्याकुलानामजस्रं व्यपनयति जनानां वासना रेणुजालं निष्प्रत्यूहमुपासिषि महि मुहुर्निःशेषदोषोच्चितो नित्यं रङ्गदुरन्तरस्य निगमस्तोमार्चिते पादुके दत्ते मूर्तिभिराधिपद्मजनिता तत्तादृशी सन्ततिः यत्सञ्चारपवित्रितक्षितिरजः पङ्क्तिं चतुष्पञ्चशैः रजसा परो रजस्तन्न खलु न लङ्केत भगवतोऽपि पदं किमुत हृदयं मदीयं भवति यदि नाम पादुके न स्यात् रजसा परो रजस्तन्न खलु न लङ्केत भगवतोऽपि पदं किमुत हृदयं मदीयं भवति यदि नाम पादुके न स्यात् विदार्घ्यसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे पराहपद्धति त्रयोदशी नादपद्धति श्रुतीनां भूषणानां ते शङ्खे रङ्गेन्द्रपादुके मितस्सङ्घर्षसञ्जातं रजः किमपि सिञ्चितं श्रुतीनां भूषणानां ते शङ्खे रङ्गेन्द्रपादुके मितस्सङ्घर्षसञ्जातं रजः किमपि सिञ्चितं मुरबिन्मणिपादुके भवत्याः स्तुतिम् आकर्णयतां मया निबद्धाम् अवतीरयसीव मञ्जुनाथैः अचमत्कारवचांसि दुर्जनानां विहितेषु अभिवादनेषु वेदैः गमनोदीरितगर्भरत्ननादा मधुरं मधुवैरिपादरक्षे भवती प्रत्यभिवादनं विदत्ते सदते किम् इहैव रङ्गनाथो मयि तिष्ठन् यदि वा पदे परस्मिन् इति पृच्छति देवि नूनमस्मान् मधुरैस्त्वं मणिपादुके निनादैः अवरोधगदस्य रङ्गभर्तुः गदिषु व्यञ्जितगर्भरत्ननादा प्रदिसंलभसीव पादुके त्वं कमलानूपुरमञ्जुसिञ्चितानां मुरभिच्चरणारविन्दरूपं महितानन्दम् अवाप्य पुरुषार्थम् अनकैर्मणिपादुके निनादैः अहमन्नाद इतीव गायसि त्वं मधुवैरिपदाम्बुजं भजन्ती मणिपादावणिमञ्जुसिञ्चितेन पठसीव मुहुस्वयं प्रजानाम् अपरोपज्ञम् अरिष्टसान्त्रिमन्त्रं श्रुतिभिः परमं पदं मुरारेः अनिदङ्कारम् अनेवम् इत्युपात्तम् इदमित्तम् इति ब्रवीषि नूनं मणिपादावणिमञ्जुभिः प्रणादैः मुनयः प्रणिधानसन्निरुद्धे हृदि रङ्गेश्वरपादुके रत्नपादुके त्वां विनिवेश्य विभावयन्त्यनन्याः प्रणवस्य प्रणिधिं तव प्रणादं मधुरं मणिपादुके प्रवृत्ते भवती रङ्गपदेर्विहारकाले अभयार्तनया समभ्युपेतान् अविसंवादयसि यतीव मञ्जुनाथैः श्रवसोर्मम पराणां दिशन्ति मणिपादावणिमञ्जुलैः प्रणादैः रमया क्षमया च दत्तहस्तं समये रङ्गधुरीनमानयेताः अनुयाति नित्यम् अमृतात्मिकां कलां तव रङ्गचन्द्रमणिपादुजङ्कृतं श्रवसो मुखेन परिभुज्य यक्षणात् अजरामरत्वम् उपयान्ति साधवः परुषैरजस्रम् असदाम् अनर्थकैः परिवादपैशुन विगद्धनादिभिः मधुकैडभारिमणिपादुके मम श्रुतिदुष्कृतानि विनिवारयस्वनैः पादुके परिजनस्य दूरतः सूचयन्ति खलु तावकाः स्वनाः लीलया भुजङ्गतल्पमुज्जतः श्रीमतः त्रिचतुर्णान् पदक्रमान् देवि दैत्यदमनाय सत्वरं प्रस्थितस्य मणिपादुके प्रभोः विश्वमङ्गलविशेषसूचकं शाकुनं तव भवति तावकमृतं दातुमर्हसि तदा मम श्रुतौ देवि रङ्गपतिरत्नपादुके
विह्वलस्य भवति यसिञ्जितं स्वादुकर्णरसनारसायनम् अहमुपरि समस्तदेवतानाम् उपरि ममैष विभाति वासुदेवः तदिह वरदरं न किञ्चिदस्मात् इति वदसीव पदावनिप्रणादैः अवनतविबुधेन्द्रमौलिमाला मधुमदशिक्षितमन्तरप्रयादा प्रथयसि परिरब्धशौरिपादा मणिकलहेन वियातजल्पितानि आस्थानेषु त्रिशमहितान् वर्तयित्वा विहारान् स्थाने स्थाने निजपरिजनं वारयित्वा यदार्हं वासागारं स्वयमुपसरन् पादुके मञ्जुनादाम् आपर्यङ्गात् न खलु भवतीं रङ्गनाथो जहाति अन्तर्न्यस्तैर्मणिभिरुदितं पादुके रङ्गबन्धौ मन्दं मन्दं निहितचरणे मञ्जुलं ते निनादं पश्यन्त्यादिक्रमपरिणदे प्राक्तनीं तां परायाः मन्ये मित्रा वरुणविषयात् उच्चरन्तीम् अवस्थां प्रख्यातानां परिषदि सदां कारयित्वा प्रतिज्ञां प्रायेण त्वां प्रथितविभवां वर्णयन्ती मया त्वं पादन्यासक्रममनुगुणं प्राप्य रङ्गादिराजात् पद्यारम्भान् गणयसि परं पादुके स्वैर्निनादैः विष्णोरस्मिन् पदसरसिजे वृद्धिभेदैर्विचित्रैः ऐदम्बर्यं निगमवचसाम् ऐककण्ठ्येन सिद्धम् इत्थं पुंसाम् अनिपुनधियां पादुके त्वं तदेव स्पृष्ट्वा सत्यं वदसि नियतं मञ्जुना सिञ्चितेन आम्नायैस्त्वाम् अनितरपरैः स्तोतुम् अभ्युद्यदानां मध्ये भक्त्या मधुविजयिनः पादुके मोहभाजां शिक्षातत्त्वस्खलितवचसां शिक्षयस्येव पुंसां मात्रादीनि स्वयमनुपदं मञ्जुभिः स्वैर्निनादैः लक्ष्मीकान्तं कमपि तरुणं रत्यया निष्पदन्तं रागाद्द्रष्टुं त्वरितमनसां राजधानी वधूनां प्रत्यादेशं भजति मधुरैः पादुके सिञ्चितैस्ते चेतोहारि कुसुमधनुषः सिञ्चिनी मञ्जुनादः रङ्गाधीशे सहकमलया सादरं यायजूकैः सारं दिव्यं सवनः विशां भोक्तुमाहूयमाने नेदीयोभिर्निगमवचसां नित्यमम्मप्रदीपैः प्रत्यालापं दिशति भवति पादुके सिञ्चितैस्वैः उपास्य नूनं मणिपादुके त्वां रङ्गे सपादाम्बुजराजहंसीं पत्युः प्रजानामलभन्तपूर्वं मञ्जुस्वनं वाहनराजहंसाः अनादिमाया रजनीवशेन प्रस्वावभाजां प्रतिबोधनार्हां पश्यामि नित्योदितवासरस्य प्रभादनान्दीमिव पादुके त्वां शृणोतु रङ्गाधिपतिः प्रजानाम् आर्तध्वनिं क्वापि समुज्जिहानम् इतीव मत्वा मणिपादुके त्वं मन्तप्रचारैर्मृदुसिञ्चितासि अन्ते ममार्तिं समैष्यदस्ताम् अग्रे शरण्या पततो मुरारेः शृणुमोपपन्नः शृणुयां भवत्याः सीतानि पादावनि सिञ्चितानि स्वाधूनि रङ्गेश्वरपादरक्षे श्रोत्रैः विबन्धस्तव सिञ्चितानि पश्यन्त्यविद्योपचितान् अशेषान् अन्तर्गतान् आत्मविदः कषायान् अवैमि रङ्गाधिपदे सकाशात् अवेशमानेषु जनेषु रक्षाम् उदारनाथा मणिपादुके त्वाम् ओमित् अनुजाक्षरमुद्गिरन्तीं मुदुद्विषः स्वैरविहारहेतुः मञ्जुस्वनान् शिक्षयसीव मातः पर्यन्तबाजोर्मणिपादरक्षे पद्माधरण्योर्मणिनूपुराणि प्रास्तानिकेषु समयेषु समागतेषु प्राप्तापदं परिचितं द्विजपुङ्गवेन पुष्णासिरङ्गनृपतेर्मणिपादुके त्वं पुण्याः घोषमिव गर्भमणिप्रणादैः आर्तध्वने उचितमुत्तरमन्दकाले कर्णेषु मञ्जुनिनतेन गरिष्यसीति वासं भजन्ति कृतिनो मणिपादरक्षे पुण्येषु देवि पुलिनेषु मरुद्वृतायाः दूत्यैर्बलैर्विमदने शकटस्य पङ्गे यात्रोत्सवेषु च विभोः प्रतिपन्नसख्या
वीराहितानि बिरुतोपहितानि नूनं मञ्जुस्वनैर्प्रतयसे मणिपादुके त्वं स्तोतुं प्रवृत्तमपि मां निगमस्तु त्वां व्यासज्यमानकरणं विषयेष्वजस्रम् अन्तर्मणिध्वनिभिः अच्युतपादुके त्वं सम्पोदयस्यनुकलं सहजानुकम्पा देवस्य दानवरिपोः मणिपादरक्षे प्रस्थानमङ्गलविदो प्रतिपन्ननादां मापैष्टसाधव इति स्वयमालपन्तीं जाने जगत्त्रयरक्षणदीक्षितां त्वां स्वच्छन्दविप्रमगतौ मणिपादुके त्वं पादारविन्दमधिगम्य परस्य पुंसः जातस्वना प्रतिपदं जपसीव सूक्तं विद्रावणं किमपि वैरिवरूदिनीनां रक्षार्थमाश्रितजनस्य समुज्जिहाने रङ्गेश्वरे शरदिशेषभुजङ्गतल्पात् नादास्तव श्रुतिसुखा मणिपादरक्षे प्रस्थानसङ्गनिनतान् प्रथमे भवन्ति नित्यं पदाम्बुरुहयोरिह गोपिकां त्वां गोपीजनप्रियतमो मणिपादरक्षे सम्पन्नघोषविभवां गतिभिर्निजाभिः प्रीत्यैव न त्यजति रङ्गसमाश्रितोऽपि प्रायः पदावणिविभो प्रणदार्तिहन्तुः प्रस्थानमङ्गलविदो प्रथमोद्यतानि त्वत्सिञ्चितानि सपति स्वयमारभन्ते कालोचितान् कनककाहलशङ्खनाथान् आम्रेडितश्रुतिगणैर्निनतैर्मणीनाम् आम्नाय वेद्यमनुभावमपङ्गुरं ते उद्गास्यतां नियतमिच्छसि सामगानां दानप्रदानमिव शौरिपदावणि त्वं रत्यासुरङ्गनृपतेर्मणिपादरक्षे त्वद्गर्भरत्नजनितः मधुरः प्रणादः सन्तर्शनोत्सुकधियां पुरसुन्दरीणां सम्पद्यते श्रवणमोहनमन्त्रघोषः आकस्मिकेषु समयेषु अपवार्यभृत्यान् अन्तःपुरं विशतिरङ्गपदौ सलीलं व्योमोहनेन भवति सदृशाम् अधीते मञ्जुस्वनेन मदनोपनिषद्रहस्यं यात्राविहारसमयेषु समुत्थितं ते रङ्गाधिपस्य चरणावनिमञ्जुनाथं पर्याकुलेन्द्रियमृगग्रहणाय पुंसां सम्मोहनं शपरगीतमिव प्रतीमः प्रायेण सह्य दुहितुर्नदराजकन्या जामादुरागमनसूचनमीहमाना मञ्जुप्रणादसुभगैर्मणिपादुके त्वाम् अन्तर्युताम् अकृतयौतकरत्नकण्ठैः नित्यं विहारसमये निगमानुयातैः विक्षेपदाण्डविदगर्भमणिप्रसूदैः नाथैः स्वयं नरकमर्दनपादरक्षे नाथावसाननिलयं मदसीवनादं साधारणेषु युवयोर्मणिपादरक्षे देवस्य दानवरिपोस्त्रिषु विक्रमेषु अद्यापि सिञ्चितमिषात् अनुवर्तमानं न्यूनाधिकत्वविषयं कलहं प्रतीमः प्रायः पदावणिविभो प्रणयापराधे मानग्रहं शमयितुं महिषी जनानाम् उच्चारयन्ति निनदैस्तव गर्भरत्नानि उद्घातमक्षरम् उपाश्रय भारतीनाम् अन्तःसरेषु पवनेषु जितेष्वभिज्ञाः प्रत्यङ्मुखीं परिणमय्य मनःप्रवृत्तिम् आस्वादयन्ति सरसं मणिपादरक्षे नाथावसानसमये भवति निनादं दाक्षिण्यमत्र नियतं नियतासुतास्मिन् इत्युद्गतो नियतमच्युतपादरक्षे प्रत्येकसंश्रितपदस्तुतये भवत्योः सङ्कर्षवादैव मध्यमणिप्रणादः सञ्चारकेलिकलहायुधगर्भरत्ना सांसिद्धिकं सकलवस्तुषु सार्वभौमं रक्षार्थिनां प्रतयसीव पदावणि त्वं रङ्गेश्वरस्य निरवग्रहमादृशंस्यं प्राप्तुं परं पुरुषयं पुरुषं मुनीनाम् अभ्यस्यताम् अनुदिनं प्रणवं त्रिमात्रं श्रीरङ्गराजचरणावनिसिञ्चितं ते सङ्गे समुन्नयन सामविशेषघोषं
नित्यं समाहितधियाम् उपदर्शयन्ती नागेशयं किमपि धाम निजोत्वभागे हृत्कर्णिकाम् अनुगता मणिपादुके त्वं मञ्जुस्वना स्फुरसि वाग्भ्रमरी परेव मानेषु दानवरिपोर्मणिपादरक्षे त्वामाश्रितेषु निगमेषु अवधीरितेषु मञ्जुस्वनैर्वदसि मैवमितीव मातः वेलां निलङ्घयिषदो मनुजान् निरोद्धुं रन्दत्सु कातरतया करणव्यपाये रङ्गोपसल्यसहितेषु जनेष्वलक्ष्यम् आसीदसि त्वरितमस्खलितानुकम्पा मादेव मञ्जुनिनता मणिपादुके त्वं भास्वत्सुवर्णवपुषां मणिपादरक्षे पद्मासहाय पदपद्मविभूषणानां मञ्जीरसिञ्जितविकल्पितमञ्जुनाथा मञ्जूषिकेव भवति निगमान्तवाचां रङ्गे सपादकमला त्वदधीनवृत्तेः अन्येषु केषुचित् अलक्ष्यमनन्यवेद्यम् आम्नाय कूढमहिभिर्मणिभिः क्वनद्भिः नेदीयसां प्रतयसीव निजानुभावं कालोपपन्नकरणात्ययनिर्विशेष्टे जातश्रमे मयि जनार्दनपादरक्षे आश्वासनाय पुरतः प्रसरन्तु मादः वार्ताहरास्तव रवाः शमितार्थयो मे संरक्षणाय समये जगदां त्रयाणां यात्रासुरङ्गनृपतेर्पदस्तुषीषु सम्पत्स्यते श्रुतिशुकैर्मणिपादरक्षे मङ्गल्यसूक्तिरनका तव मञ्जुनाथैः गर्भोपलैर्गमनवेगवशात् विलोलैः वाचालिता मधुपितो मणिपादुके त्वं प्रस्तौषि भावितधियां पदिदेवयाने प्रस्थानमङ्गलमृदङ्गविशेषघोषं पर्यङ्गमाश्रितवतो मणिपादुके त्वं पादं विहाय परिकल्पितमौनमुद्रा श्रोतुं प्रभोरवसरं दिशशिव मातः नाभिः सरोजशयितार्पकशामगीतिं भोगाय देवि भवति मणिपादरक्षे पद्मासहायमधिरोप्य भुजङ्गतल्पे विश्वस्य गुप्तिमधिकृत्य विहारहीना वाचं यमा किमपि चिन्तयतीव कार्यं नित्यप्रबोधसुभगे पुरुषे परस्मिन् निद्रामुपेयुषि तदेकविहारशीला मञ्जुस्वनं विजहति मणिपादुके त्वं संवेशमिच्छसि परं चरणान्तिगस्ता दास्यं विहाय किमपि स्थितमाश्रयन्ती रङ्गेश्वरेण सहिता मणिमण्डपेषु मञ्जुस्वनेषु विरतेष्वपि विश्वमेतत् मौनेन हन्त भवति मुखरीकरोति विस्मापितेव भवति मणिपादरक्षे वैरोचनेर्वितरणेन तथाविधेन एतावतालमिति देवि गृहीतपादा नादं त्रिविक्रमम् अवारयतेव नादैः सामानिरङ्गनृपतिः सरसं च गीतं लीलागतेषु विनिवारयति स्वतन्त्रः श्रोतुं तव श्रुतिसुखानि विशेषवेदी मञ्जूनि काञ्चन पदावनि सिञ्चितानि तत्तादृशीं प्रतयता रुचिरां स्वरेखां वर्णाधिकेन मधुसूदनपादरक्षे पश्यन्ति चित्तनिकषे विनिवेश्य सन्तो मञ्जुस्वनेन तव नैकमिकं सुवर्णं मुक्तस्य हन्त भवतीं स्तुवतो ममैतानि आकर्ण्य नूनमयतायतजल्पितानि इत्थम् वद त्वमिति शिक्षयितुं प्रणातान् मञ्जून् उदीरयसि माधवपादुके त्वम् आदौ सहस्रमिति यत् सहसा मयोक्तं दुष्टुषदा निरवधिं महिमार्णवं ते आम्रेडयस्यद किमेतत् अमृष्यमाणा मञ्जुस्वनेन मधुजिन्मणिपादुके त्वं परिमितपरिबर्हं पादुके सञ्चरिष्णौ त्वयि विनिहितपादे लीलया रङ्गनाथे नियमयति विपञ्चिं नित्यमेकान्तसेवी निशमयितुमुदारान् नारदस्ते निनादान् विहरति विशिखायां रङ्गनाथे सलीलं गमनवशविलोलैः गर्भरत्नैः क्वनन्त्याः मणिवलयनिनादैर्मञ्जुलैस्ते दिशन्ति प्रतिवचनमुदारं पादुके पौरनार्यः अनुकृतसवनीय
स्तोत्रशस्त्रां निनादैः अनुगदनिगमां त्वाम् आस्थितो रङ्गनाथः अनितरविबुधार्हम् अव्यमास्वादयिष्यन् विशति चरणरक्षे यज्ञवाडं द्विजानां चरणकमलमेतत् रङ्गनाथस्य नित्यं शरणमिति जनानां दर्शयन्ति यथावत् प्रतिपदमपि हृत्यं पादुके स्वादुभावान् अनुवदति परं ते नादमाम्नाय पङ्क्तिः सहितभुजगतल्पे त्वत्सनादे प्रजानां प्रतिभयशमनाय प्रस्थिते रङ्गनाथे प्रथममुदयमानः पादुके धूर्यघोषात् प्रतिफलति निनादः पाञ्चजन्यद्वितीयः वगुलतरतनुस्त्वं संहितां यामपश्यः श्रुतिपरिषदि तस्याः सौरभं योजयन्ति हरिचरणसरोजा मोदसम्मोदितायाः प्रतिपदरमणीयः पादुके ते निनादाः तनुतनयनिघन्तुः जैत्रयात्रानुकूले शरदुपगमकाले सख्यजामापदन्ति श्रुतिमधुरमुदारां शिक्षितुं ते निनादं परिहृतनिजवासाः पादुके राजहंसाः विहरणसमयेषु प्रत्यहं रङ्गभर्तुः शरणनकमयूखैः सोत्तरीया विशुद्धैः परिणमयसि नाथं पादुके रङ्गगर्भरत्नैः दमयितुमिव शिक्ष्यात् दीर्घिका राजहंसान् परिषदि विरधायां पादुके रङ्गभर्तुः परिजनमपवार्य प्रस्थितस्यावरोधान् मणिनिकरसमुद्यन् मञ्जुनाथापदेशात् अभिलभसि यदार्हं नूनम् आलोकशब्दं गुरुजननियतं तद् गोपिकानां सहस्रं दिनकरतनयायाः सैकते दिव्यगोपः वशमनयनयत्नात् वंशनाथानुयातैः तव खलु पदरक्षे तादृशैर्मञ्जुनाथैः निजपदविनिवेशान् निर्विशेषप्रचारान् परिणमयति भक्तान् रङ्गनाथो यथा माम् इति विहरणकाले मञ्जुसिञ्चा विशेषैः हितमुपदिशशिव प्राणिनां पादुके त्वम् अयमयमिति तैस्तैः कल्पिता नत्वभेदान् प्रतिपदमवलोक्य प्राणिनां व्याकुलानां चटुलमणिकलापैः शौरिपादावनित्वम् उकरयसि विहारैः मुक्तिघण्टापदाख्यं पदकमलमुदारं दर्शयन्ति मुरारेः कलमधुरनिनादा गर्भरत्नैर्विलोलैः विषमविषयतृष्णा व्याकुलानि प्रजानाम् अभिमुखयसि नूनं पादुके मानसानि मधुरिपुपदरक्षे मन्दबुद्धौ समयित्वाम् अनवधिमहिमानं त्वत्प्रसादास्तुवाने मणिनिकरसमुद्रैर्मञ्जुनाथैः कवीनां उपरमयसि तांस्तान् नूनमुत्सेगवादान् शरणमुपगते त्वां शार्ङ्गिनः पादरक्षे सहृदिति विधिचित्तं त्यक्तुकामे विमोहात् प्रचलितमणिजालव्यञ्जितैः स्वैः अलमलमिति नूनं मारयस्यादरेण विकलकर्णवृत्तो विह्वलाङ्गे विलक्षं विलपति महिमोहात् बिभ्रति शौरिपादं परिसरमधिगन्तुं पश्यपादावनित्वं प्रतिपयमखिलं ते पर्शयन्ति निनादैः कर्णविगमकाले कालहूङ्कारशङ्की धृतपदमुपगच्छन् दत्तहस्तप्रियाभ्यां परिणमयतु कर्णे रङ्गनाथ स्वयं नः प्रणवमिव भवत्याः पादुके मञ्जुनाथं कमलवनसखीं तां कौमुदीम् उद्वहन्तीं सवितमुपनयन्ति तादृशं रङ्गचन्द्रं प्रलयदिनसमुद्धान् पादुके मामकीनान् प्रशमय परितापान् शीतलैः सिञ्चितैः स्वैः प्रशमयतु भयं नः पश्चिमश्वासकाले रहसि विहरणं ते रङ्गनाथेन सार्धं नियतमनुविदत्ते पादुके यन्निनादो निखिलभुवनरक्षा घोषणा घोषलीलं त्रिकविनिहितहस्तं चिन्तयित्वा कृतान्तं गदवधि हृदि मोहं गच्छता जीवितेन परिकलयतु बोधं पादुके सिञ्चितं ते त्वरयितुमिव सज्जं त्वद्विधेयं मुकुन्दम् उपग्नं संविद्धेः उपनिषदु बोद्घातवचनं तव श्रावं श्रुतिशुभगमन्तर्मणिरवं विजृम्भन्ते नूनं मधुमधुनपादावनि मम
द्रवीभूतद्राक्षा मधुमधुरीणा पणितयः विलासैः क्रीणन्तो निखिलजनचेतांसि विविधाः विहारास्ते रङ्गक्षितिरमणपादावणिमुहुः विगाहान्ता मन्तर्मम विलुडदन्तर्मणिशिला कलात्कारव्याजाक्षरतमृतधारा दमनयः श्रुतिश्रेणीस्तेय श्रुतिसुभगसिञ्चा मुखरितां भजे मत्वां पद्मा रमणचरणत्रायिणि वरं न मुद्रा निद्राण द्रविणगण दविश्राणन दशा विशालाहङ्कारं कमपि कन हुङ्कारपरुषं दैवदत् श्रीरङ्गक्षितिपदिपदत्रायिणीणां भवत्या कश्चिन्ता रणरणकपङ्गाय रणितं शरीरेष्वं भावं प्रतेति यथा कर्णनवशात् ननः कर्णे भावि यममैष घण्टा गणगणः परित्रस्ता पुण्यद्रवपदनवेगात् प्रथमतः क्षरद्भिः श्रीरङ्गक्षितिरमणपादावणितदा निदामासुर्देवा बलिमदनसम्भ्रममनकैः प्राणातैस्ते सद्यः पदकमलविक्रान्तिपिशुनैः स्वेषु स्वेषु पदेषु किं नियमयस्यष्टौ दिशामीश्वरान् स्वैरालापकथाः प्रवर्तयसि किं त्रय्या सहासीनया रङ्गेशयस्य समस्तलोकमहितं प्राप्ता पदाम्बोरुहं मा वैशीरिति मामुदीरयसि वा मुञ्जुस्वनैः पादुके रङ्गे देवि रथाङ्गपाणिचरणस्वच्छन्दलीलासखी स्तोकास्पन्दितरम्यविभ्रमगति प्रस्तावकं तावकं कालोपाकतकालकिङ्करचमू हूङ्गारपारम्परी दुर्वारप्रतिभावधूकमनकं श्रोष्यामि सिञ्चारवम् त्वत्सिञ्चारवशर्करा रससदा स्वादात् सदा मुन्मता मातर्माधवपादुके बहुविधां प्रायश्रुतिर्मुह्यति सारासारसकृद्विमर्शनपरिम्लानाक्षरग्रन्थिभिः ग्रन्थैस्त्वाम् इह वर्ण्याम्यहम् अधस्तास्त्रपावर्जितः तवाम्ब किल केलतां गतिवशेन गर्भास्मनां रमारमणपादुके किमपि मञ्जुभिः सिञ्चितैः पदस्तुतिविधायिभिः त्वदनुभावसिद्धान्तिभिः सयूद्यकलहायितं श्रुतिसदं समापद्यते क्षिपति मणिपादरक्षेनाथैर्नूनं समाश्रितत्राणे रङ्गेश्वरस्य भवति रक्षापेक्षा प्रदीक्षणविलम्बं क्षिपति मणिपादरक्षेनाथैर्नूनं समाश्रितत्राणे रङ्गेश्वरस्य भवति रक्षापेक्षा प्रदीक्षणविलम्बं कवितार्घ्य सिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद् वेङ्कटनाथस्य वेदान्ताचार्यकृतिषु श्रीरङ्गनाथपादुका सहस्रे नाथपद्धति चतुर्दशी।